ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओह कस्मिंश्चित् विषये वयं प्रतिबद्धाः स्मः। कस्मिन् विषयविशेषे एव विषयविशेषस्य निरूपणे सृष्टिविषये मतभेदो अस्ति। कुतः इत्येत् तेषां जीवनगतविषयः प्रपञ्चस्तु सर्वेषां पुरतः अस्त्येव। प्रपञ्चस्तु सर्वेषां पुरतः अस्ति, किन्तु तस्य कारणवर्णने एव मतभेदो अस्ति। जगत् प्रकृतितः जायते अथवा चैतन्यात् जायते। तत्र साङ्ख्याः मन्यन्ते प्रकृतिरेव संकल्पं कृत्वा पञ्चभूतानि जनयति इति। किन्तु प्रकृतेः संकल्पसामर्थ्यमेव नास्ति, प्रकृतेः संकल्पशक्तिरेव नास्ति। कथं कर्तुं शक्नोति? एवं कुर्यात्, प्रकृति ईश्वराधीनतया कुर्यात्। तत्रापि ईश्वराधीना अपि प्रकृति कथं स्रष्टुं शक्नोति? यथा जडपदार्थः चैतन्यम् आश्रितोपि कर्तुं न शक्नोति। चैतन्यपुरुषः एव कुर्यात्, जडपदार्थस्तु केवलं तस्य परिकरं भवेत्। केवलं तस्य परिकरम् अथवा साधनं भवितुमर्हति। ईश्वरस्य आश्रयणेनापि संकल्पः कर्तुं न शक्नोति। एवं किल? ईश्वरस्य आश्रयणेनापि संकल्पं कर्तुं न शक्नोति। अस्तु, एतत् साङ्ख्यविषये एव चर्चा कृता अस्माभिरिति अवाभ्यामिति भाति पूर्वस्मिन् पाठे। तत् कियत् पर्यन्तम् आगतमिति स्पष्टतया न स्मरामि। बहवो दिनानि अतीतानि इति। अतः एव अग्रे गच्छामः। 33 भाष्यभागः। चैतन्यरूपा चैतन्यस्वरूपः चैतन्यस्वरूपः परमात्मा एक एव आसीत् जगतः सृष्टेः पूर्वं। सदैव सौम्य किं तत्? सदैव इदमग्र आसीत् इति वाक्यमस्ति खलु। आत्मा वा इदमेक एव अग्र आसीत्, नान्यत् किञ्चन मिषत्। मिषत् इत्युक्ते मिषत् वा अमिषत् वा नान्यन्नासीत्, नान्यदपि आसीत्। अत्र जडं वा चेतनं वा तत् आत्मनः सकाशात् नासीत् किमपि, केवलम् आत्मैव आसीत् इति प्रथममन्त्रे प्रोक्तम्। सः संकल्पं कृत्वा स ईक्षत। ईक्षत इत्युक्ते ऐक्षत इति वक्तव्यम्। ईक्षत इति वैदिकप्रयोगः। स ऐक्षत। किमाकर्षयत्? लोकान् सृजै इति। लोकान् अहं सृजै इति संकल्पं कृत्वा जगदसृजत् इति प्रथममन्त्रः अभूत्। किं द्वितीयमन्त्रे लोकान् असृजत्, तृतीयमन्त्रे स ईक्षत इमेनु लोकाः एवम् अपश्यत्, दृष्ट्वा च सन्तुष्टो अभवत्। ओहो इमे लोकाः। अधुना इमान् तृतीयमन्त्रमेव पठामः वयम्। एवं किल? तृतीयमन्त्रस्य भाष्यं पठामि। सर्वप्राणि कर्मफलोपादानाधिष्ठानभूतान् चतुरो लोकान् सृष्ट्वा। अत्र लोकस्वभावः वर्ण्यते। लोकाः नाम के? को लोकः? लोकः कः? लोकस्य स्वरूपं किं? तत् कस्य कार्यं? तस्य प्रयोजनं किम्? एतत् सर्वं ज्ञातव्यं। लोकस्य स्वरूपं किं? विविधपदार्थाः इन्द्रियवेद्याः पदार्थाः सन्ति।
इंद्रियैः अनुभूयमानाः पदार्थाः इंद्रियमनसाम् इंद्रियमनोभिः अनुभूयमान पदार्थाः यत्र सन्ति स एव लोकः। अतएव मुण्डकभाष्ये लोकशब्दस्य व्युत्पत्त्यर्थः एवं प्रतिपादितः। मुण्डकभाष्ये लोक्यते अनुभूयते इति लोकः। लोकः कः? अनुभूयमान विशेषः लोकः। अनुभूयमान विषयविशेषः लोकः। लोकः अनुभव विषयः लोकः, तत्र कश्चन भेदः। एकेन अनुभूयते चेत् भोगाः भोग्याः एवमेव उच्यन्ते, किन्तु ते एव भोगाः लोकाः कदा उच्यन्ते? समष्टिजीवानां समष्टिजीवैरनुभूयमानाः भोगाः सर्वे आहत्य लोकाः उच्यन्ते। अत्र भाष्ये पश्य, सर्वप्राणि सर्वेषां प्राणिनां कर्मफल, सर्वेषां प्राणिनां कर्माणि सन्ति, कर्मणां फलानि सन्ति, न तु एकस्यैव। बहूनां जीवानां बहुभिः जीवैः आचरितकर्मणां यत् फलरूपमस्ति फलोपादान अधिष्ठानभूतान्। फलस्य उपादान अधिष्ठानं, फलानाम् उपादानं स्वीकारः। उपादान अधिष्ठानम्, अधिष्ठानम् इत्युक्ते आधारभूतः। फलानाम् उपादानम् इत्युक्ते अनुभवः अपि वक्तुं शक्यते। तत् फलानाम् ಉಪಾದಾಯ ಮೀನ್ಸ್ ಹ್ಯಾವಿಂಗ್ ಟೇಕನ್, ಅದೆಲ್ಲ ಒಂದು ಕಡೆ ತಗೊಂಡು ಎಂದರ್ಥ. ತಗೊಳ್ಳುವುದು ಅಂದರೆ ಉಪಾದಾನಂ ಇತ್ಯುಕ್ತೆ ತತ್ ಸರ್ವೇಷಾಂ ಸ್ವೀಕಾರ, ಸರ್ವೇಷಾಂ ಫಲಾನಾಂ ಏಕತ್ರೀಕರಣಂ ಇತ್ಯೇವ ಅರ್ಥಃ. ತತ್ ಏಕತ್ರ ಅನುಭೂಯಂತೆ ತತ್ ಅನುಭವಸ್ಥಾನಂ ಅಧಿಷ್ಠಾನಂ. ಅಧಿಷ್ಠಾನಮಿತಿ ತತ್ರ ಅಧಿ ಇತಿ ಉಪಸರ್ಗಂ ಪೃಥಕ್ಕೃತ್ಯ ಸ್ಥಾನಂ ಇತಿ ಅವಗಚ್ಚ. ತತ್ರ ಸ್ಥಾನಶಬ್ದೋ अस्ति. अधिष्ठानम् इत्युक्ते किञ्चित् स्थानम्, अनुभवस्थानम्, उपादान अधिष्ठानम् अथवा अनुभव अधिष्ठानम्. उपादानम् इत्युक्ते स्वीकारः, अनुभवः, तस्य अधिष्ठानम् इत्युक्ते अनुभवाय स्थानम्. उपादान अधिष्ठानभूतान् चतुरो लोकान् सृष्ट्वा. तत्र लोकाः के अम्बः मरीचि मरमापः इत्यादि. स्वर्गाद् उपरितनलोकः स्वर्गलोकः, स्वर्गात् अधोलोकः मनुष्यलोकः, ततोपि अधस्तनलोकः नरको वा अथवा नरकलोको वा अथवा को अस्ति अन्यः पशुपक्षादयः, एतत् अधोलोकः उच्यते। अत्र लोकाः बहुविधाः किं सन्ति? अत्र वैदेशिकमतेषु एकः एव स्वर्गलोकः तेषां, सर्वेषाम् एक एव स्वर्गलोकः, सर्वेषाम् अन्येषां स्वभिन्नभूतानां सर्वेषां नरकलोकः, एवं द्वावेव लोकौ। किन्तु अस्माकं तु ऊर्ध्वलोकाः बहवः सन्ति, अधोलोकाः अपि अनेके सन्ति। किं कारणम्? अस्मल्लोकः तेषां लोकयोर्भेदः कः? अस्मल्लोकः कर्मजन्यः, एवं किल? कर्मजन्यः एकं तस्य लक्षणम्। अस्मल्लोकः कर्मजन्यः, द्वितीयश्च अनित्यः। अस्मल्लोकः कर्मजन्यः, कर्मानुगुण्येन तज्जायते। अनित्यश्च, यावत् कर्मफलं स्थास्यति तावदेव तस्य अनुभवो भवति। तस्य क्षीणे सति लोकानुभवोऽपि क्षीयते। कर्म इत्युक्ते कर्मफलमेव, कर्मफलमपि कर्म इव उच्यते। कर्म इत्युक्ते कर्मफलं, तत् कर्मणि क्षीणे सति लोकानुभवोऽपि क्षीयते। क्षीयते इत्युक्ते को अर्थः?
तत् परित्यज्य पुनः भूलोकम् आयाति, लोकान्तरं गच्छति। किन्तु तेषां लोकः न तु कर्मजन्यः, केवलम् ईश्वरेच्छयैव दीयते। ईश्वर स्वेच्छया केभ्यश्चित् स्वर्गं ददाति, केभ्यश्चित् नरकं ददाति। एटर्नल नरकमिति नरकशब्दः न युज्यते, तथा अनुवादः न कार्यः। ते हेवन् एंड हेल् इति वदन्ति। स तु न तु कर्मफलजन्यः, स्वर्गो वा नरको वा तेषां हेवन् वा हेल् वा न कर्मफल न कर्मजन्यः। द्वितीयस्तु अस्माकं तु कर्मफलत्वात् अनित्यः, तेषाम् अनित्यो न भवति शाश्वतः। ईश्वरेणैव दीयते, सन्तुष्टेन ईश्वरेण दीयते, तावदेव। सन्तुष्टेन ईश्वरेण दीयते, सर्वेषाम् एकरूपः। तत्रापि स्वकीय कर्मानुगुण्येन योग्यतानुगुण्येन नास्ति। जीवभेदः, तेषाम् अन्तःकरणभेदः नास्ति, सर्वेषाम् एकरूप अनुभवः। अत्र पश्य, सर्वेषाम् एकरूपः अनुभवः कथं भवितुमर्हति? एवं दोषं न गणयन्ति। विवेकपूर्वको नास्ति तेषां लोकः, अविवेकतया लोकस्य कल्पना क्रियते। अविवेकेन सर्वेषाम् एकरूपः। सोऽपि लोकः कथं प्राप्यते? केन कारणेन? ईश्वरेच्छया, सन्तुष्टेन ईश्वरेण दीयते। अस्तु, ईश्वरसन्तोषोऽपि किं निमित्तम्? ईश्वरः केन कारणेन सन्तोष्यते? ईश्वरस्य सन्तोषः कथं प्राप्यते? तस्य विश्वासेन। यदि तं विश्वस्यति, तस्य जनसमुदायं प्रविशति, तस्य विश्वासिजनानां समुदायं प्रविशति, तं विश्वस्यति। आदौ तस्य विश्वासो नाम कः? तस्मिन् ईश्वरे विश्वासो नाम ईश्वरस्य आयोजनमपि विश्वस्यति। आयोजनमित्युक्ते प्लान् इति किमुच्यते कन्नडभाषायां? ಪ್ಲ್ಯಾನ್ಗೆ ಏನು ಹೇಳ್ತಾರೆ? ಪ್ಲ್ಯಾನ್ ಭಗವಂತಂದು ಬಿಡು, ಜನರಲ್ ಪ್ಲ್ಯಾನ್ಗೆ ಕನ್ನಡದಲ್ಲಿ ಏನು ಹೇಳ್ತಾರೆ? ಯೋಜನೆ. ತದೇವ ವದಾಮಿ, ಯೋಜನಂ. तो ईश्वर योजनम। ईश्वरः कः? ईश्वरस्य इच्छा ईश्वरस्य योजनम। ईश्वरस्य इच्छा, ईश्वरः अकारणमेव जगत् सृष्टुमिच्छति, तत्रापि जीवान् सृष्टुमिच्छति। जीवान् सृष्ट्वा एवं एवं कुरु, मयि विश्वासं कुरु, मदुक्तिम् आचर, मदाज्ञाम् अनुतिष्ठ, तेन तव त्वयि सन्तुष्टो भवामि, स्वर्गं प्रेषयामि। तस्य इच्छा अस्ति, तस्य योजनमस्ति। तस्य इच्छां योजनं यो विश्वस्यति, अनुकूलतया वर्तते, ईश्वरः तेन सन्तुष्टः, तन् स्वर्गं ददाति। ईश्वरस्य इच्छयैव जगत् सृष्टम्। ईश्वरस्य इच्छा अस्ति, सर्वेपि मयि विश्वासं कुर्युः, मदुक्तिम् आचरेयुः। समुदायो भूत्वा सामुदायिकजनाः ये मां न विश्वस्यन्ति, तान् पीडयेयुः। ये मनुष्यसमाजम् अहं द्विधा विभजामि। तेषां देवः एवं वदति, तेषां गाड्, मनुष्यसमाजं द्विधा विभजामि। मम सविश्वासिनः सविश्वासाः अविश्वासाः, मयि विश्वासवन्तः विश्वासरहिताः। मम विश्वासिनः अविश्वासिनो जनान् पीडयेयुः, अपहरेयुः, तेषां सम्पच्च अपहरेयुः, तान् पीडयेयुः, मदुक्तिम् आचरेयुः। 10 कमाण्ड्मेण्ट्स् इति सन्ति
एवमेव एवं ये कुर्वन्ति मम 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 प्रीतिपात्राः भवन्ति, तेन मरणात् परं स्वर्गं प्राप्नुवन्ति, शाश्वतस्वर्गम्। अत्र पश्य, ईश्वरः मनुष्यवत् इच्छावान् भवति। अस्माकम् ईश्वरः वैयक्तिक इच्छाः न भवन्ति। ईश्वरसङ्कल्पः यदुच्यते लोकानुग्रहार्थं समष्टिजनानां जीवानां पापपुण्यानुगुण्येनैव ईश्वरसङ्कल्पः। ईश्वरस्य स्वकीयसङ्कल्पो न भवति। कुतः ईश्वरः, अस्माकम् ईश्वरः मनुष्यवत् जीवो न भवति, इस् नाट् एन् इण्डिविजुवल्। न जीवः, अस्माकम् ईश्वरः न जीवः, अतएव तस्य वैयक्तिक इच्छाः न भवन्ति। ये इच्छाः इत्युक्ते संकल्पाः ये उच्यन्ते, ते संकल्पास्तु जीवानाम् अनुग्रहरूपाः एव संकल्पाः। जीवानाम् अनुग्रह इत्युक्ते तेषां पुण्यपापानुगुण्येन तत् पुण्यपापानुगुण्येन पुण्यैः प्रेरितः सुखं ददाति अथवा सुखानुभवानि अनुभवपदार्थान् सृजति, जगत् सृजति, पदार्थान् सृजति, तेषां पुण्यपापानुगुण्येन। यथा कश्चन कुम्भकारः, कुम्भकारस्य वा अथवा किमुच्यते तक्षस्य वा, कुम्भकारस्य वा तक्षस्य वा गृहं गत्वा ईदृशकुम्भम् अहमिच्छामि इति उक्त्वा तस्य समीपे कुम्भः सिद्धः अस्ति चेत् तत् गृह्णाति, तत् क्रीत्वा आयाति। यदि न सिद्धः, ईदृशकुम्भः मम अपेक्षितः इति उक्त्वा आयाति, सः कुम्भं सिद्धं करोति। कुलालः कुम्भं कथं निर्माति, किमर्थं निर्माति? तद् उपभोक्तॄणां, कन्स्यूमर्स्, उपभोक्ता इति कन्स्यूमर्, उपभोक्तॄणाम् इच्छानुगुण्येनैव कुम्भान् निर्माति। घटान् कथं निर्माति? उपभोक्तॄणाम् इच्छानुगुण्येन। तस्य स्वकीयसङ्कल्पो न भवति। कुम्भकारस्य भवति किम्? अत्रापि पश्य, अत्रापि भेदो अस्ति। वैदेशिक उत्पादकाः, वैदेशिक आधुनिक उत्पादकाः, मॉडर्न इंडस्ट्रियलिस्ट प्रोड्यूसर्स, ते किम् उत्पादयन्ति? स्वयम् उत्पाद्य उपभोक्तृषु इच्छाः जनयित्वा विक्रीणन्ति, स्वकीय पदार्थान् विक्रीणन्ति। दिस् इज कॉल्ड कंस्यूमरिज्म इति उच्यते। उपभोक्तृवादः इति हिंदी भाषायाम् उच्यते। कर्नाटक भाषायामपि एवमेव उपभोक्तृवादः। ನಾನು ಹೇಳಿದ್ದು ನಿಮಗೆ ಕೇಳಿಸ್ತಾ ಇದೆಯಾ? ನೀವೆಲ್ಲಕ್ಕೆ ಹಾಂ ಹಾಂ ಹೇಳ್ತಾ ಇದ್ದೀರಾ. ಐ ಆಮ್ ನಾಟ್ ಏಬಲ್ ಟು ಅಂಡರ್ಸ್ಟ್ಯಾಂಡ್. ಹಾಂ, ಓಕೆ. ಅಥವಾ ಕನ್ನಡದಲ್ಲೇ ಹೇಳಲ್ಲ? ಹಾಂ, ಓಕೆ. ಸೊ उपभोक्तृवादः इत्युच्यते। वैदेशिक उत्पादकाः स्वेच्छानुसारेण पदार्थान् उत्पाद्य उपभोक्तृषु तदानुगुण्येन इच्छां जनयित्वा विक्रीणन्ति। यथा क्रीणीयुः तथा कुर्वन्ति। किन्तु अस्मत् कुम्भकारं पश्य, तक्षं पश्य, किमुच्यते तन्तुवायाः इत्युक्ते सर्वेपि ये कर्मकराः भारतदेशे आसन्, प्राचीनकर्मकराः, हस्त किमुच्यते शिल्पिनः, आल् हेण्डिक्राफ्ट्स्, आर्टिसन्स्, ते
उपभोक्तॄणाम् इच्छानुगुण्येनैव कुर्वन्ति। उपभोक्ता ईदृशघटमिच्छति तादृशमेव उत्पादयति। ईदृशवस्त्रमिच्छति तेषाम् अपेक्षानुगुण्येन वस्त्रं निर्माति। स्वकीय इच्छानुगुण्येन न निर्माति। अस्माकम् ईश्वरोऽपि अस्मत् शास्त्रे ईश्वरः यथा वर्णितः तदानुगुण्येन अस्मत् प्रोड्यूसर्स् आल्सो, अस्मत् उत्पादकाः अपि तथैव प्रवर्तन्ते ईश्वरवत्। ईश्वरवत् इत्युक्ते उपभोक्तॄणाम् इच्छानुगुण्येनैव पदार्थान् सृजन्ति। किन्तु वैदेशिकाः उत्पादकाः बैबल् कुरान् आदि ग्रन्थेषु यादृशः ईश्वरः तादृशः एव तेषाम् उत्पादकाः भवन्ति। दट्स् वै पूर्वमपि मया उक्तं यत् आधुनिक वेस्टर्न् कल्चर्, वेस्टर्न् सिविलैजेशन् इति वदन्ति तत् सर्वं बैबल् आश्रितमेव इति। मया उक्ते सति ते मन्यन्ते नो तत् बैबल् विरोधिनः, ते आधुनिक नागरिकता अथवा सभ्यता इति वदन्ति हिंदी भाषायाम्। आधुनिकसभ्यतायाः मूलम् अन्यः एव, न तु बैबल् परित्यज्य एव आधुनिकसभ्यता उत्पन्ना इति वदन्ति। किन्तु आधुनिक वैदेशिक सभ्यता बैबल् आश्रिता एव। यद्यपि मुखे बैबल् आश्रिता इत्युक्ते वयं तस्य विरोधं कुर्मः। यथा ब्रिटिश् जनानां काले बैबल् नाम गृहीत्वा उपदिश्यते चेत् अस्मद् भारतीयाः विरोधं कुर्वन्ति इति बैबल् नाम अगृहीत्वा तदेव ते एव सिद्धान्ताः, ते एव विचाराः आनीताः नाम अगृहीत्वा। अत एव पश्य, ते उत्पादकस्यैव इच्छा अस्ति, अहं धनिको भवितुमिच्छामि, अहं किमपि उत्पाद्य जनेभ्यः विक्रीय पदार्थान् उत्पाद्य, भोगपदार्थान् उत्पाद्य जनेभ्यः विक्रीय, उपभोक्तृभ्यः विक्रीय धनं सम्पादयितुम् इच्छामि। स्वकीय धनसम्पादनायैव एवम् उत्पादयति, विक्रीणीते च, विक्रीणाति च, एवं किल। किन्तु अस्मत् प्राचीनं पश्य, अस्मत् कुम्भकारा, तन्तुवाया, तक्षादयः ये कर्मकराः सन्ति, उत्पादकाः सन्ति, ते अस्मत् संस्कृतिं पश्यन्ति। अस्मत् संस्कृतौ आयुर्वेदानुगुण्येन चतुर्विधपुरुषार्थानुगुण्येन के पदार्थाः उपयोक्तव्याः इति सर्वैरपि मिलित्वा निश्चितः। चतुर्विधपुरुषार्थानुगुण्येन इहलोकसुखं परलोकसुखं मोक्षार्थं ये पदार्थाः अपेक्षिताः, तत्र पर्यावरणरक्षणमपि भवेत्, मनुष्याणाम् उपयोगोपि भवेत्, परलोकपुण्यमपि भवेत्। परलोकपुण्यार्थमपि केचन शास्त्रीयकर्मसु उपयुज्यमानपदार्थाः सन्ति, केचन यज्ञयागादिषु उपयुज्यमानपदार्थाः सन्ति। यज्ञयागादिषु, पूजाकर्मसु, व्रतादिषु उपयुज्यमानपदार्थाः सन्ति, केचन उपभोगयोग्याः सन्ति, साक्षात् उपभोगयोग्याः। एवं साक्षात् इहलोके चतुर्विधपुरुषार्थसिद्धये ये उपभोगयोग्याः सन्ति, केचन शास्त्रीयकर्मसु उपयुज्यमानपदार्थाः सन्ति। एतान् पदार्थानेव समाजस्य अपेक्षानुगुण्येन ते सृजन्ति। कमपि पश्य, कमपि कुम्भकारं वा, कमपि वस्त्रकारं वा, कमपि गत्वा पृच्छ, ईदृशः कुम्भः, अहम् ईदृशं कुम्भम् इच्छामि, ईदृशः कुम्भः लभ्यते किम्? पृष्ठे सति स वदति, तादृशः कुम्भं पूर्वमहम् अकार्षं, पूर्वं निर्मितवान्, किन्तु येषु दिनेषु जनाः न क्रीणन्ति, अत एव तं त्यक्तवानहं, तस्य निर्माणं त्यक्तवानहं, तस्य विक्रयः येषु दिनेषु न जायते।
अस्ति, यदि यदि तस्य विक्रयणाय जनानाम् आशा अस्ति चेत्, अभिलाषा अस्ति चेत् करोमि। यदि अधिकजनाः गृह्णन्ति तर्हि क्रीणन्ति तर्हि करोमि। अत्र पश्य, कुम्भकारस्य स्वकीयसङ्कल्पो नास्ति, ईश्वरवद् वर्तते, स्वधर्मम् आचरति। ईश्वरः लोकान् अनुगृह्णन् जगत् सृजति। कुम्भकारादयः अपि तथैव ईश्वरवदेव कुर्वन्ति, लोकानाम् अनुग्रहार्थं स्वकीयधर्मम् आचरति, धर्मार्थं सृजति। लोकानुग्रहार्थं लोकैरपेक्षितं सृष्ट्वा स्वधर्मम् आचरति। अत्र लोकः किमिच्छेदित्युक्ते तत्रस्थ ब्राह्मणक्षत्रियादयः अथवा सर्ववर्णिकाः जनाः चतुर्विधपुरुषार्थाः के सन्ति, तदर्थं के अपेक्षिताः, यथा पर्यावरणं न नश्येत्, आरोग्यञ्च न नश्येत्, भोगञ्च भवेत्, पुनः परलोकसाधनञ्च भवेत्। एतत् सर्वं विचार्य एते पदार्थाः एवं उपभोक्तव्याः उपयोक्तव्याः इति सर्वैर्निश्चितः। ये पदार्थाः निश्चिताः तानेव सः सृजति। अस्मत्कर्मकराः तानेव सृजन्ति। जनानाम् अभिलाषानुगुण्येन उपयोगानुगुण्येन सृजति। अतएव स्वकीयसङ्कल्पो न भवति, लोकानुग्रहार्थमेव सङ्कल्पः। ईश्वरसङ्कल्पोऽपि जीवानां पुण्यपापानुगुण्येनैव। स्वर्गं किमर्थं सृजति? जीवाः सन्ति, सुखाभिलाषिणः जीवाः सन्ति। मनुष्यलोकं किमर्थं सृजति? मनुष्यलोके एतादृशकर्माणि कर्तुम् इच्छामः, एतादृशकर्माणि कर्तुमिच्छामि, एतादृशभोगान् प्राप्तुमिच्छामि। अस्तु नाम, जीवानाम् अभिलाषानुगुण्येन मनुष्यलोकं तथा निर्माति। अत्र ईश्वरस्य स्वकीय इच्छा नास्ति। अतएव ईश्वरः न मनुष्यवत् जीवः। जीवस्य स्वकीय इच्छा भवन्ति, जीवस्य स्वकीय इच्छा भवति, ईश्वरस्य न भवति। जीवानाम् अनुगुण्येनैव। See, अस्मत् conception of our Ishvara अन्यादृश एव. You can see them, the whole the Western civilization is Bible based. अहं बहुधा दृष्टोऽहम्। एवं बहवो विषयाः तत्र बैबल बेस्ड एव दृश्यन्ते। ते सर्वेपि बैबल ईश्वरो वा, बैबल कार्याणि वा, ईश्वरस्य योजनं वा, तेषाम् ईश्वर इत्युक्ते देवः, तेषां देवस्य विचाराः सर्वेपि जीववदेव सन्ति। अतएव तेषां जीवमतमेव। किन्तु ते कथं वर्णयन्ति? ते वैदेशिकाः, प्रमुखतया मिशनरी जनाः, प्रचारकाः, ते बैबिलादि मतप्रचारकाः कथं वर्णयन्ति? ते आत्मनो मतं, तेषां मतं बैबल क्रिस्तुमतम् अथवा किमुच्यते दट् कुरान् मतं, तन्मतं तु ईश्वरमतम् इति, ईश्वरप्रेरितमतं। किन्तु हिन्दूमतं तु मनुष्यात् जातम् इति, मनुष्यकल्पितमतम् इति, मनुष्यकल्पितमतं। ते हिन्दूजनाः वदन्ति अस्माकं मतं न केनचित् निर्मितम्, अनादिकालात् आयाति, अस्मत् मतस्य संस्थापको नास्ति। अतएव न मनुष्यनिर्मितम् अस्माकं मतम् इति हैन्दवाः वदन्ति। ते वर्णयन्ति अस्माकमेव ईश्वरप्रेरणया उत्पन्नं मतम्। अतएव अस्माकमेव दैवमतं, युष्माकं हिन्दूनां बौद्धानां सर्वेषामपि मनुष्यमतमेव। Yours is man-made, ours is God's religion, revelation, revealed religion. Yours is a natural religion or man-made religion. Ours is God-made religion. एतादृश वर्णनं बहुकालात् ब्रिटिश कालात् अथवा ततः पूर्वकालादपि भारतदेशे प्रसिद्धो अस्ति। किन्तु अस्मत् भारतीयैः पण्डितैः तेषां पूर्वपक्षीकृत्य तेषां विचारः न कृतः। तेषां मते दोषाः के न विचारिताः।
तैः यथा प्रतिपादितं तथैव अङ्गीकृतम् अस्मज्जनैः। अतएव ईश्वरः स्वकीयसङ्कल्परहितः। यदस्ति चेत् ईश्वरस्य सङ्कल्पः लोकानाम् अनुग्रहरूपसङ्कल्प एव अस्ति, सत्यसङ्कल्पः। ईश्वरः स्वकीयसङ्कल्पो नास्ति, यद्यस्ति लोकस्य अनुग्रह, जीवानाम् अनुग्रह निग्रहानुग्रहरूपसङ्कल्प एव। लोकानाम् अथवा जीवा, लोक इत्युक्ते जीव एव, जीवानां निग्रहानुग्रह एव रूप एव सङ्कल्पः। निग्रहानुग्रहरूपसङ्कल्प इत्युक्ते जीवाभिलषिताः जीवाभिलषितान् पदार्थान् तेषां पुण्यपापानुगुण्येन सृजति। अतएव प्रथममन्त्रे उक्तं किमुक्तं? स ईक्षता लोकान् स ईक्षता लोकान् सृजायिति। लोकान् असृजत्। लोकाः किमर्थम्? अत्र पश्य, बैबलादिग्रन्थेषु, बैबल् इत्युक्ते सर्वेपि त्रयोपि ग्रन्थाः, तेषां त्रयोपि त्रयाणां मतानां त्रयोपि ग्रन्थाः एकरूप एव अस्ति तेषाम्। अत एव एके उक्ते त्रयो अपि आयान्ति। एकस्मिन् उक्ते सति त्रयः अपि आयान्ति, त्रयः अपि ग्रन्थाः आयान्ति। सर्वेषाम् एकरूप एव सिद्धान्तः। ईश्वरः सृजति, जगत् सृजति। किमर्थं सृजति? तेषां सृष्टिकाण्डं पश्य। आदौ बैबल्, ओल्ड् टेस्टमेण्ट् इति, इञ्जील् इति वदन्ति हिन्दी भाषायां, प्रथम निबन्धनं, द ओल्ड् टेस्टमेण्ट् इति प्रथमनिबन्धनं, प्राचीननिबन्धनम् इति। ओल्ड् टेस्टमेण्ट् आदिमकाण्डे, आदिमग्रन्थे सृष्टि, पेण्टट्यूच् इति वदन्ति, पञ्चकाण्डानि। तेषु पञ्चकाण्डेषु सृष्ट्यादिकं वर्णितमस्ति। ईश्वरः किमर्थम् असृजत् जगत्? वो तो भगवान की, ईश्वर का मौज है, दे कॉल इट। इट इज हिज गॉड्स विश दैट ही वांटेड टू क्रिएट एंड ही क्रिएटेड। और अथवा ते वदन्ति ईश्वरः जनान् सृष्ट्वा जनेभ्यो प्रदर्शयितुमिच्छति, अहमेव सर्वोत्कृष्टः। आत्मनः सर्वोत्कृष्टतां प्रदर्शयितुमिच्छति, अत एव जगदसृजत् इति वदन्ति। किमर्थं जगत् सृजति? जीवेभ्यो आत्मनः उत्कर्षं प्रदर्शयितुमिच्छति। इन्सेक्यूर् फेल्लो इस् लैक् अनदर् जीव। सामान्य जीववत् इन्सेक्यूर् फेल्लो असुरक्षाम् अनुभवति, अभद्रताभावम् असुरक्षाभावम् अनुभवति। अतएव जीवान् सृष्ट्वा तेभ्यः किञ्चित् तान् निग्रहीतुमिच्छति, स्ववशे स्थापयितुमिच्छति। कदाचित् पीडयित्वा, कदाचित् किमपि उपभोगान् दत्वा, कदाचित् किञ्चित् अनुकूलं कृत्वा, कदाचित् पीडयित्वा, अहमेव उत्कृष्टः, त्वत्तोपि उत्कृष्टः, त्वं मदधीनः इति अन्यान् तर्जयितुमिच्छति। तर्जनेन जनाः किं भवन्ति? भीताः सन्तः ईश्वरम् अनुसर्तुमिच्छन्ति। भीताः सन्तः ईश्वरः शरणं प्राप्य आत्मानं समर्प्य ईश्वरवचनं श्रोतुमिच्छन्ति। तेन ईश्वरः सन्तुष्टो भवति। ईश्वरः कर्मानुगुण्येन लोकं, स्वर्गलोकं वा नरकं वा किमर्थं न ददाति? ईश्वरः कर्मानुगुण्येन न ददाति। कुतः? मत्सन्तुष्टि असन्तुष्ट्यानुगुण्येन। यदि जीवेन अहं सन्तुष्टोऽस्मि तस्मै स्वर्गं ददामि, असन्तुष्टोऽस्मि तस्मै नरकं ददामि। अस्तु, केन स्वं सन्तुष्टोऽसि असन्तुष्टोऽसि? यो मां विश्वस्यति, मम योजनां विश्वस्यति, मदिच्छानुगुण्येनैव चलति, सः मत्प्रीतिपात्रं भवति, तमेव अहं स्वर्गं प्रेषयामि, अन्यान् सर्वानपि नरकं प्रेषयामि। ईश्वरस्य वैयक्तिक इच्छा एव अनुसरेयुः जनाः। वैयक्तिक कामनापूर्तिं कुर्यात्। स्वकीय कामः अस्ति ईश्वरस्य,
तस्य कामपूर्तिं यः करोति तेन सन्तुष्टः सन् स्वर्गं ददाति। सामान्य मनुष्यवद् भवति। अतएव एतेषां सर्वत्र उपद्रवः पीडा समस्त मनुष्येषु उपद्रवमतानि ते जातानि। उपद्रवमतानि किमर्थं? पीडा एव तेषां मतम्। एतत् सर्वम् उपद्रवः पीडाता किमर्थम् उत्पन्ना? ईश्वरस्वभावः एव तथा। तेषाम् ईश्वरः न अस्माकम् ईश्वरः। तेषां गाड् अथवा अल्ला इत्यादिकं यहोवा इति। यहोवा गाड् अल्ला इति। यहूदी मते यहोवा इत्युच्यते, क्रिस्तु मते गाड् उच्यते, देन् कुरान् मते अल्ला इत्युच्यते। यहोवा गाड् किमुच्यते? अल्ला। त्रयाणाम् एक एव अर्थः। अथवा यहोवा स्वभावः एव एवमस्ति। आत्मनः तुष्टिमिच्छति, न तु स्वकीय जीवानां कर्मानुगुण्येन फलं न ददाति। कर्म किमपि कुरु, पापं वा पुण्यं वा, तद् न गणयामि। जनान् पीडया, तदपि न गणयामि। यद् मदधीनोऽसि मयि विश्वासं करोषि चेत् स्वर्गं दास्यामि, शाश्वतस्वर्गम्। ईश्वरसन्तुष्टिः तद्देवस्य यहोवा सन्तोष एव मुख्यः। तव पुण्यपापानि अनपेक्षितानि। अत एव पश्य कथं ते प्रवर्तन्ते, समस्तभारते कथं ते वर्तन्ते। उत्पीडकाः एव जाताः। कुतः? तेषां मतमेव तथा उपदिशति। समयो जातः अल्लवे? अग्रे श्वस्तनपाठे अनुवर्तयिष्ये। तुलनात्मकं तेषां मतम् अस्माकम् आध्यात्मिकमतं, धार्मिकमतं, तेषां तु केवलं राजकीयं बुद्ध्या उत्पन्नम्। उभयोः तुलनापूर्वकम् अध्ययनं कर्तव्यमासीत्, परीक्षा कर्तव्या आसीत्, अस्माभिर्न कृता न कृता। अत एव अयं भेदः नावगत एव। एवं कृते इतोपि अस्ति। अत एव ईश्वरः ससङ्कल्पं लोकान् सृजति, लोकपालान् सृजति। पश्य, लोकान् सृजति, लोकार्थम् आदौ विराट् पुरुषं सृजति, लोकपालान् सृजति, लोके अनुभवान् सृजति, भोगपदार्थान् सृजति। एतत् सर्वं सङ्कल्पानुगुण्येन। ईश्वरस्य स्वकीयसङ्कल्पो न भवति, जीवानां पुण्यपापानुगुण्येन। ईश्वरः तटस्थः चिन्मात्रस्वरूपः। एवम् अस्माकं सिद्धान्तः। अस्माकं जनानां हिन्दूधर्मस्य वैशिष्ट्यमेव न ज्ञायते। कुतः? हिन्दूधर्ममपि इस्लां क्रिस्तुं मतानुगुण्येनैव व्याख्यातं येषु दिनेषु। हिन्दूधर्मोऽपि इस्लां क्रिस्तानुगुण्येनैव व्याख्यातः। अत एव अस्मज्जनाः हिन्दूधर्मम् इस्लामानुगुण्येनैव जानन्ति। अस्माकं वैशिष्ट्यं पृथक्तया न जानन्त्येव। कुत्रचिदपि तुलनात्मक विचारः न कृतः, परीक्षा न कृतैव। कथं ज्ञायते अस्माकं वैशिष्ट्यम्? अल्लवे? अदु प्राब्लम्। So when we know it, then we should study Hindu Shastras Hindu दृष्ट्या। तत् कथा ज्ञायते? तुलनायां कृतायामेव वैशिष्ट्यं ज्ञायते। अस्तु, ओम शांति शांति शांति। आयतप्ಪ, अनंत श्वे अनुवर्तयिष्ये। नाळे कंटिन्यू, टुमारो विल कंटिन्यू। ओके। ओम